दुर्गादेव्ये नमः. मंगळवार विशेषमध्ये श्रवण करत आहात देवी स्तुती. गणेश ग्रह नक्षत्र योगिनी राशिरूपिणीं देवीं मंत्रमयीं नौमि मातृकापीठरूपिणीं प्रणमामि महादेवीं मातृकां परमेश्वरीं कालहल्लोहलोल्लोह कलानाशनकारिणीं यदक्षरेकमात्रेऽपि संसिद्धे स्पर्धते नरः रविताक्षेन्दुकन्दर्पे शङ्करानलविष्णुभिः यदक्षरशशिज्योत्स्नामण्डितं भुवनत्रयं वन्दे सर्वेश्वरीं देवीं महाश्रीसिद्धमातृकां यदक्षरमहासूत्रप्रोतमेतज्जगत्त्रयं ब्रह्माण्डादिकटाहन्तं तां वन्दे सिद्धमातृकां यदेकादशमाधारं बीजं कोणत्रयोद्भवं ब्रह्माण्डादिकटाहन्तं जगदद्यापि दृश्यते अकचादितटोन्नद्धयपयशाक्षरवर्गिणीं ज्येष्ठाङ्गबाहुरुत्कण्ठकटिपादनिवासिनीं नौमिकाक्षरोद्धारां सारात्सारं परात्परां प्रणमामि महादेवीं परमानन्दरूपिणीं अथापि यस्य जानन्ति न मनागपि देवताः इयं कस्मात् क्वनिकेनेति स्वरूपा रूपभावनाम्.